सत्यं वच्मि अवक्तं वाम् अवक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवामूचारमशिष्यम् अवपश्चात्तात् अवपरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोन्धात्तात् अवाधरात्तात् सर्वतोमां पाहि पाहि समन्तात् संवाममेस्तं चिन्मयः समानन्दमयस्तं ब्रह्ममयः तं सच्चिदानन्दात्मदेयोऽसि तं प्रत्यक्षं ब्रह्मादि सङ्गानमया विज्ञानमयोऽसि सर्वं जगदिदन्वत्तो जायते सर्वं जगदिदन्वत्तस्तिष्ठति सर्वं जगदिदन्वयमयमेष्यसि सर्वं जगदिदन्वयप्रत्येति तं भोमिरापोनलाललो नमः पञ्चत्वारि वाक्पदानि तं गुणत्रयातीतः तं देहत्रयातीतः तं कालत्रयातीतः तं मूलाधारे स्थितोऽसि नित्यम् तं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ते नित्यम् तं ब्रह्मात्तं विष्णुस्तं रुद्रस्तमिन्द्रस्तमग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्भवस्वरा गणादे पूर्वमुच्चार्य वर्णादे सदनन्तरम् अनुस्वारपरतरः अर्धें दुरसितं कारेण रुद्धम् एतत्तव मनस्वरूपम् सैषा गणेश विद्या गणगणजिः यशदुर्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् कथञ्चवरनं हस्ते बिभ्राणं मूषिकध्वजं रक्तल्लम्बोदरं शूर्पकर्णकं रक्तवासदं रक्तगन्धारविद्याङ्गं रक्तपुष्पैः सपूजितं भक्तानिगम्बरं देवं जगत्कारणमर्चितम् आगद्धोजं च संस्कारो प्रकृते पुरुषात्तरम् एवं ध्यायतया नित्यं सयोगे योगिनां मनः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्थलौनभोदराय एकदन्ताय विघ्नविनाशिने च वशदाय श्रीवरदमूर्तये नमो नमः भद्रं दधातु ॐ नं नमस्ते गणपतये प्रत्यक्षं दत्तमसि तमेव केवलं गत्तासि तमेव केवलं हत्तासि तमेव केवलं धत्तासि तमेव सर्वं खल्विदं ब्रह्मासि तं साक्षादात्मासि नित्यम् अदं वच्मि सत्यं वच्मि अवक्तं वाम् अवक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानूचारमवशिष्यम् अवपश्चात्तात् अवपरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोद्धात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्तं चिन्मयः समानन्दमयस्तं ब्रह्ममयः तं सच्चिदानन्दात्मदेयोऽसि तं प्रत्यक्षं ब्रह्मादि मन्दानमया विज्ञानमयोऽसि सर्वं जगदिदं दत्ता जायते सर्वं जगदिदं दत्तस्तिष्ठति सर्वं जगदिदन्वयमयमेष्यसि सर्वं जगदिदन्वयप्रत्येति तं भौमिरापोनलानुलो नमः पञ्चत्वारि वाक्पदानि तं गुणत्रयातीतः तं देहत्रयातीतः तं कालत्रयातीतः तं मूलाधारे स्थितोऽसि नित्यम् तं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ते नित्यम् तं ब्रह्मात्तं विष्णुस्तं रुद्रस्तमिन्द्रस्तमग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्म भूर्भुवस्सुवरो गणानि पूर्वमुच्चार्य वर्णानि सदनन्तरम् अनुस्वारपरतरः अर्धें दुरसितं तारेण रुद्धम् एतत्तव मनस्वरूपम् अकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् सगम्भ्यता सन्धिः सैषा गणेशी विद्या गणगणजिः विशदुर्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः
एकदन्ताय विद्महे वक्रतुण्डाय धीमहि ध्यात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रथं च वरदं वस्तेर्घ्राणं मोषिगद्भजं रक्तल्लम्बोदरं शूर्पकर्णकं भक्तवासदं रक्तकं धारलिप्ताङ्गं भक्तपुष्पैः सपूजितं भक्तानिगम्बनं देवं जगत्कारणमच्युतम् आवद्भूतं च हस्त्यादपिकुटेः पुरुषात्तरम् एवं ध्यायते यो नित्यं स योगी योगिनाम्बरः नमो व्रातपदये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः भद्रं दधातु ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रपञ्चभूतोऽधिपतये नमः नमस्ते अस्तु धन्वने बाहुभ्यां वदते नमः या वेह शिवतमा शिवं बभोवदे धनः शिवाशरव्याय नमदयानो रुद्रमणया या ते रुद्रशिवाधनो रघोरापापकाशिने अयानस्तनवासन्तमया गिरिशन्ताभिजाकशीः यामशिं गिरिशन्तहस्ते भविष्यस्तवे शिवाङ्गरित्कृताङ्गनमाहिगुंसे पुरिहं जगद शिवेन वचसा गिरिशाच्चापधामसि नः सर्वमिञ्जगदक्ष्मगो समना असद अध्यवोचति भक्ता प्रथमो देव्या भजग अहेकश्च सर्वाः जम्भयन् सर्वाश्च यातधान्यः असौम्यस्ताम्र अर्णवदमप्रस्वमङ्गलः ये चेमागं रुद्रा अभितो दिक्षुश्रुता सहस्रश वैशाखुम्भेन एमहे असंयो वसरपदनीलग्रीवो विलोहतः उदेनं गोपादशन्नदहार्यः उदेनं विश्वाभूताशतस्तोमलयादनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मेढले अथोदय सत्पारोऽहं तेभ्यो गणं नमः धन्वस्तुभयोरात्मयोद्या प्रपञ्चधन्वस्तुभयोरात्मयोद्या याश्च देहस्तेन परादा भगववा अपदत्यदरस्तकं सहस्राक्ष सदेशते विजयहृजानामकाशपानः सुमना भव नित्यं धनः कपद्यना विशदय मानवागं कृता अनेशन्नस्येषव आभरस्य रशङ्गतिः याते हेतुर्मेढस्तमहस्ते भवमदे धनुः अया अस्मात् विश्वदस्तमयक्ष्मया परिभया नमस्ते अस्माय धायानादाय दृष्टवे भाभ्या वजते नमः बाहुभ्या तव धन्वने परिधे धन्वनो हेतुरस्मान् नक्त विश्वदः अथोयन्द्रवाणे अस्मन्यदेहद शम्भवे नमः ॐ नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरां तगाय त्रिकाग्निकालाय कालाग्नि रुद्राय नीलकण्ठाय मत्यञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशाञ्जपदये नमो नमः वृक्षेभ्यः हरिकेशेभ्यः पशूनां पदये नमो नमः सस्मिञ्जराय द्विषेपदे पथेनां पदये नमो नमः पपुषाय व्याधनेन्नाना पदये नमो नमः हरिकेशाय पवेतने पुष्टानां पदये नमो नमः भवस्य हेत्येजगदां पदये नमो नमः रुद्राय ददाविने क्षेत्राणां पदये नमो नमः स्तूताय हंजायमनानां पदये नमो नमः रोहिताय स्तपदये वृक्षाणां पदये नमो नमः मन्त्रिणे वाणजाय वृक्षाणां पदये नमो नमः भवन्तये वारिवस्तुना योषधीनां पदये नमो नमः वच्चेर्घोषाय कन्दयने मत्तीनां पदये नमो नमः कृष्णवेदाय धावदेहत्तनां पदये नमः नमः सहमानाय न व्याधनीनां पदये नमो नमः कुलभारशङ्किने स्तेनानां पदये नमो नमः निशङ्करशब्दस्कराणां पदये नमो नमः वञ्चते परिवञ्चते स्तायूनां पदये नमो नमः निचेरवे प्रचरायारण्यानां पदये नमो नमः स्मृताविभ्य इहागं सद्ध्यामष्टदां पदये नमो नमः समद्भ्य नक्तञ्जलद्भत्रिकुन्दानां पदये नमो नमः वष्णेशने गिरिजनाय गुलिञ्चानां पदये नमो नमः शिवद्भोदन्रावभ्यश्च वो नमो नमः आदन्बानेभ्यः प्रत्यदधानेभ्यश्च वो नमो नमः आदिच्छद्भ्य शिरद्भ्यश्च वो नमो नमः सद्भ्य विद्युद्भ्यश्च वो नमो नमः आशीनेभ्यश्च यानेभ्यश्च वो नमो नमः समद्भ्य जाग्रद्भ्यश्च वो नमो नमः स्तिष्ठद्भ्य दावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमः अश्वेभ्यः अश्वपतिभ्यश्च वो नमः नमः व्याधनेभ्यः विच्यन्तेभ्यश्च वो नमो नमः उगणाभ्यस्तकंधरेभ्यश्च वो नमो नमः वृत्सेभ्यः वृत्सपतिभ्यश्च वो नमो नमः रातेभ्यः व्रातपतिभ्यश्च वो नमो नमः गणेभ्यः गणपतिभ्यश्च वो नमो नमः वरूपेभ्यः विश्वरूपेभ्यश्च वो नमो नमः महद्भ्यः शुल्लकेभ्यश्च वो नमो नमः रथेभ्यः रथेभ्यश्च वो नमो नमः रथेभ्यः रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रभ्यश्च
शत्रुभ्यः संगहेतृभ्यश्च वो नमो नमस्तक्षभ्योऽर्धकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यः निषादेभ्यश्च वो नमो नमः ज्वालनमगभ्यश्च वो नमो नमः नवेभ्यश्च वो नमो नमः स्वभ्यः स्वपतिभ्यश्च वो नमः नमो भवाय रुद्राय नमः शर्वाय पशुपतये नमो नीलग्रीवाय श्रीकण्ठाय नमः कपत्रेवृतिकेशाय नमः सहस्राक्षाय सुदर्मणे नमः गिरिशाभुष्टाय नमः मेढष्टवाय हृदये नमः रस्वाय वामनाय नमः बृहदेशाय नमः मत्स्याय वामस्वाय वामनाय नमः बृहदे वृषेय नमः वृद्धाय संबद्धये नमः अग्रयाय प्रथमाय नमः आशवे राजराय नमः शीघ्राय शीघ्राय ऊर्जाय अस्मन्याय नमः स्वभक्त्याय दीप्याय नमः ज्येष्ठाय कनिष्ठाय नमः पूर्वजाय वरजाय नमः मध्यमाय वल्लभाय नमः धन्याय बुद्ध्याय नमः स्वाभ्याय हृदयाय नमः याम्याय क्षेम्याय वरवर्याय हर्याय नमः स्वाभ्याय सान्याय नमः वन्याय वश्याय नमः शिवाय परश्वराय नमः आशुरेवाय प्रधाय नमः शूराय अवघण्टने नमः वर्मिणे वरोधने नमः वर्मिणे वजने नमः शिवाय हृदयनाय नमः दन्तभ्याय अनन्याय नमः कृष्णवे संहाय नमः रूढाय भयाय नमः लिङ्गणे ये नमने तेन पुटे नमः नमः लिङ्गणे नमः कृष्णे कृष्णे नमः भवत्याय नमः सर्वज्ञाय नमः काट्याय परेक्षाय नमः हृदयाय देश्याय नमः पामज्ञाय नमः शिष्याय नमः अलाप्याय लप्याय ऊर्जाय सूर्याय नमः कन्याय हत्याय नमः अवगरमाणाय रत्ने नमः भवाय रुद्राय नमः शर्वाय हृदय नमो नीलग्रीवाय श्रीकण्ठाय नमः कवने चक्रकेशाय नमः सहस्राक्षाय नमः हृदयाय नमः मेढष्टवाय नमः अस्माय वामनाय नमः हृदये नमः संबद्धये नमः प्रियाय नमः माधवे राजाय शीघ्राय शीघ्राय ऊर्जाय अस्मन्याय नमः स्वभक्त्याय दीप्याय नमः ज्येष्ठाय कृष्णाय पूर्वजाय हृदयाय नमः मध्यमाय वल्लभाय नमः धन्याय बुद्ध्याय नमः स्वाभ्याय हृदयाय नमः याम्याय क्षेम्याय वरवर्याय हर्याय नमः श्लोक्याय सान्याय नमः वन्याय वक्ष्याय नमः शवाय परश्वराय नमः आशुरेवाय प्रधाय नमः शूराय अवघण्टने नमः वर्मिणे वरोधने नमः वर्मिणे वजने नमः शिवाय हृदयनाय नमो दन्तभ्याय हन्याय नमः कृष्णवे संहाय नमः रूढाय भयाय नमः लिङ्गणे वेशवने नमः देशने वेदा धने नमः स्वाधानने नमः शक्त्याय मत्स्याय नमः काट्याय नीत्याय नमः सूर्याय सरस्याय नमः नाट्याय वेदाय नमः पूज्याय हत्याय नमः वश्याय नमः मेघ्याय विद्याय मेधयाय सत्याय नमः वात्याय हेष्म्याय नमः वास्तव्याय वास्तवाय हरोम हर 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 नमः समाय रुद्राय नमस्ताम्राय चरुणाय आंजनेय स्वामी లోపల తేరుని తీసుకుంటా తేరు నేను నా ఆసనం పక్కన తీరుగా పక్కన ఓం హరోం హర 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 నమ सोमाय रुद्राय नमस्ताम्राय रुणाय नमः सिंहाय पटवे नमो अग्राय भीमाय नमो अग्रे कंठ दिस्को नमो उग्राय भीमाय नमो अग्रे वधाय दूरे वधाय नमः अम्बरे हनीशे नमः हरिकेशे नमस्काराय नमः संभवे मयाभवे नमः शंकराय मेश्वराय नमः शिवाय शिवराय नमः कीर्त्याय पूर्याय नमः कार्याय आर्याय नमः पदनाय भोजनाय नमः कार्याय राज्याय नमः शिष्याय हेम्याय नमः शिवस्याय समार्याय नमः सत्याय नमः हेनाय नमः सत्याय नमः भोज्याय हत्याय नमः सत्याय वेद्याय नमः काट्याय परेक्षाय नमः हृदयाय वेद्याय नमः पारमहत्याय रस्याय नमः शिष्याय हत्याय नमः सत्याय रस्याय नमः ऊर्जाय पूर्ण्याय कन्याय नमः हत्याय नमः भगवानाय हरजने नमः कुलदेव तत्सर्वदेव नमः वस्त्रेभ्यो देवाय नमः नमः क्षीरकेभ्यो नमः मत्स्येभ्यो नमः अन्नदेभ्यो नमः आयवस्येभ्यः
ते सहस्रं देवयोन्यस्मन्यवन्दिताः सहस्रानधावाहवास्वेदयः आगामीनाभगः परादीनामधागति सहस्रानः गोयर्गाभूम्याम् एतागुलकर्मामसि अस्मिन् महच्चलेन्द्रस्यरुदाधि निरग्रीवाश्चिगन्धाः निर्वाधर्तमाजराः निरग्रीवाश्चिगन्धाः निरग्रीवालोहदाः ये भूतानामधिपतिगागच्छवद्यः ये अन्येषु विविध्यन्ति पात्रेषु वदोजनानां ये पदां प्रदक्षेरवदायुष्मदः ये तीर्थानि प्रदन्वृतावन्ताभ्यङ्गनः एतावन्तस्य भूयागमः चन्द्ररुद्राविरस्तरे येषागं हन्मामसि नमोरुद्रेभ्यो ये भृज्या येऽन्तरिक्षे ये दिव्येषामन्नं नाद परिशमशवस्तेभ्यो दशप्राचि दशदक्षिणादशप्रदेशे अथोदेशे तथोध्वास्तेभ्यो नमस्तेन प्रयजनविष्णोशनाद्वेषितं यम्भे दधामि यम्भगं जयामहे दुकन्तं पश्यवर्धनं गुरुवायुवन्धनानुमृत्योरुक्षेमामदानाद यो रुद्रो अग्नो यो अप्सयवो हरिहयो रुद्रो विश्वा ओनावेशतस्मै रुद्राय नमोऽस्तु एति हतवेरं वासा पुत्रं देशे एति हतवेरं वासा मृत्योमृत्योहिन्दवे ताड्यक्यस्वरवार्वजामहे शवे स्वाहा मृत्यवे स्वाहा रोमाविशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदाशिव यजमानानां सर्वापमृत्युर्नश्चित्पायुर्वर्धदा दीर्घमायोः अज्ञाविष्णुसोमे यमावद्धन्तवाङ्गिरः सुम्नेर्वाजे फलागतः राजश्च मे प्रदवश्च मे प्रीतश्च मे प्रजितश्च मे तेजश्च मे कृतश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे धृतश्च मे ज्योतिश्च मे शिवश्च मे प्राणश्च मे मानश्च मे ज्ञानश्च मे हश्च मे चित्तञ्च महाधीरञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च महोदश्च मे रहचाच मे जराजम आत्मानि मे तनोश्च मे कर्मज मे परमज मे घानज मे प्राणज मे ब्रह्मज मे शरीराणज मे ज्येष्ठञ्च माधिपत्यञ्च मे मय्यश्च मे भावश्च मे वश्च मे भच्च मे येमाज मे मयमाज मे वनमाज मे प्रजमाज मे अस्माज मे द्राहुयाज मे वृद्धञ्च मे बुद्धच्च मे सत्यञ्च मे हद्धाज मे जगच्च मे धनञ्च मे रत्मे धेच्च मे विराजमूलश्च मे ज्ञानञ्च मे निष्कमानञ्च मे सूक्ष्मञ्च मे सुगतञ्च मे वृद्धञ्च मे वेदञ्च मे भोगञ्च मे अमृतञ्च मे सुगञ्च मे सुगतञ्च माध्यञ्च मध्यच्च मे सप्रेट प्रियञ्च मे वयश्च मे प्रियञ्च मे गावश्च मे गावश्च मे सोमरसश्च मे भद्रञ्च मे श्रेयश्च मे वस्तश्च मे हश्च मे वयश्च मे प्रियञ्च मे अन्ताज मे भक्ताज मे क्षेमश्च मे रजश्च मे विष्णुञ्च मे महच्च मे संविच्च मे ज्ञातञ्च मे सूश्च मे पुदोश्च मे धीरञ्च मे हयश्च मे अतञ्च मे मृतञ्च मे क्ष्मञ्च मे नामयश्च मे जीवालश्च मे दीर्घायुष्मञ्च मे अमित्रञ्च मे भयञ्च मे सुमञ्च मे देवञ्च मे सूषाज मे शरणञ्च मे ॐ शान्तिः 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 ॐ ऊर्ज मे सूर्यराज मे प्रियश्च मे रजश्च मे गरुञ्च मे हत्यश्च मे देवश्च मे हश्च मे मृतश्च मे येत्रञ्च मोद्धर्यञ्च मे वैश्च मे राजश्च मे पुष्टञ्च मे वृक्षश्च मे भुज मे भुज मे भुज मे भोजश्च मे पूर्णञ्च मे भुजश्च मे पीडश्च मे पूजमाश्च मे नञ्च मे क्षच्च मे प्रियश्च मे जवाश्च मे आशाश्च मे जलाश्च मे मुद्गाश्च मे खल्वाश्च मे बोधोमाश्च मे असुराश्च मे प्रियङ्गमश्च मे नमश्च मे श्यामागाश्च मे नीवाराश्च मे अस्माज मे मृत्तिकाज मे गरजश्च मे परमदाश्च मे उत्साश्च मे स्वमेश्च मे हिरण्यञ्च मे निश्च मे श्रीहञ्च मे नमश्च मे रामञ्च मे रोहञ्च मे कृष्णनामश्च मे गृहञ्च मोसलेश्च मे गुप्तहत्यञ्च मे गुप्तहत्यञ्च मे राम्यात्मधवारण्याश्च यज्ञेन प्रबन्धां वृत्तिञ्च मे वृत्तिश्च मे भोजञ्च मे भोजश्च मे वृत्तिश्च मे वृत्तिश्च मे कर्मच मे हस्तश्च मे धृश्च मे देवश्च मे यश्च मे यश्च मे अग्निश्च मे इन्द्रश्च मे श्रावश्च मे इन्द्रश्च मे सविताज इन्द्रश्च मे बृहस्पतिः इन्द्रश्च मे ओषाज मे इन्द्रश्च मे सहस्रश्च मे इन्द्रश्च मे मित्रश्च मे इन्द्रश्च मे वरुणश्च मे इन्द्रश्च मे त्वष्टाज इन्द्रश्च मे धाताज इन्द्रश्च मे विष्णुश्च इन्द्रश्च मे ईश्वराज इन्द्रश्च मे मरुश्च इन्द्रश्च मे विश्वेज मे देवा इन्द्रश्च मे अनिवेज इन्द्रश्च मे इन्द्रक्षञ्च मे इन्द्रश्च मे योश्च मे इन्द्रश्च मे जहश्च मे इन्द्रश्च मे मूर्धाय मे इन्द्रश्च मे प्रजापतिश्च मे इन्द्रश्च मे अगोहश्च मे रश्मिश्च मे राभ्यश्च मेधिपतिश्च मे भागंश्च मे अन्तर्याश्च मे ऐन्द्रवायश्च मे मैत्रावरणश्च मे आश्विनश्च मे वृत्प्रस्थानश्च मे शुक्रश्च मे मध्येजमागणश्च मे वैश्वदेवश्च मे धर्मश्च मे वैश्वासमेघाश्च मेदिग्राह्याश्च मे इन्द्राग्श्च मे वैश्वदेवश्च मे मरुत्मदीयाश्च मे महेन्द्रश्च मे आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे ओष्टश्च मे वात्मीवरश्च मे हानजाजश्च मे चेतमश्च मे बलिश्च मे वेदश्च मे विष्णुयाश्च मे वेदश्च मे नमनाश्च मे रावाणश्च मे सर्वश्च वर्वाच मे निरवणेज मे त्वमेव मे वाद्याज मे वरवत्तम आनवनीश्च मे अग्निधञ्च मे अविद्धाञ्च मे प्रकाश्च मे सदश्च मे रोणाश्च मे अजदाश्च मे ममलश्च मे स्पगाकारश्च मे अग्निश्च मे धर्मश्च मे अग्नश्च
अग्निश्च मे सूर्यश्च मे प्राणश्च मे श्वमेधश्च मे पृथिवी मे तृतीयश्च मे तृतीयश्च मे त्योश्च मे चतुर्विंशं मुख्यमे काममे सर्वमे दीक्षामे सर्वस्वश्च मे पंचमे होरात्रयो दृष्ट्या तद्वन्द्वे नज्ञं वेदा अर्थाश्च मे वत्साश्च मे तेजश्च मे त्रिवेदमे शिवाश्च मे त्रिवेदमे पंचाश्च मे पंचावेदमे तपस्तश्च मे व्यवस्थाश्च मे देवाश्च मे देवहेदमे स्थवाश्च मे अष्टवेदमे अक्षाश्च मे वशाश्च मे नरश्च मे वेहत्वे रत्नाश्च मे तेरश्चमात् आयुर्यज्ञेन गणपताम् प्राणो यज्ञेन गणपताम् अपानो यज्ञेन गणपता ज्ञानो यज्ञेन गणपता चक्षुर् यज्ञेन गणपता श्रोत्रं यज्ञेन गणपता मनो यज्ञेन गणपता यज्ञेन गणपता आत्मा यज्ञेन गणपता यज्ञो यज्ञेन गणपता एकाच मे तस्तश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिकंशश्च मे त्रयस्त्रिकंशश्च मे चतुस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिकंशश्च मे हत्रिकंशश्च मे चत्वारिकंशश्च मे चतुश्चत्वारिकंशश्च मे अष्टाचत्वारिकंशश्च मे पादश्च पदवश्च वेदश्च कृतश्च मूर्धादिविष्णेश्चान्त्यायनश्चान्तश्च भुवनश्च भुवनश्चादिपदश्च ईडादेवः अनुर्यज्ञने बृहस्पतिरक्षा पदानि जगम्यद्विश्वे देव सोक्तवारि पृथिवीमातरमामाहिगंशे अधमनुष्ये अधजनुष्ये अधिपक्ष्यामधिपक्ष्यामधिदेन देवेभ्यः पादमुज्जां स्तूढेन्या मनुष्येभ्यस्तम्म देवावन्त शोभायै यतरोणवदन्तो ॐ शान्तिः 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 ॐ अच्छन्यो रावणीमहे गाजं विघ्नाय गाजं जिज्ञपतये दैवी स्वस्तिरस्तुनः स्वस्तिरमारुढेभ्यः ऊर्ध्वञ्जिकादिभेदं तन्नास्पत्यपदे सञ्जलस्पदे ॐ शान्तिः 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 सात्वतीर्थापुरुषः सहस्राक्षरसहस्रवार प्रभवं विश्ववाविश्वा अत्यरस्तत्तदाङ्गं गृहेवेगं सर्वा यद्भुवनं यद्भवया वदावदत्तस्तेषानः यदन्नेन उदरहति वेदानाश्वहेमा अदोऽध्ययकस्य मूर्धः आदोऽस्य विश्वाभूतानि जपादस्यामृतं दिवि विवादोद्भवते पुरुषः आरोस्यः भवात्मनः शासनासने तस्मात् गिराणजायथा यानोदुगोषः यानोऽत्यर्चिता पश्चाद्भवनमरः चन्द्रनमिषः देवाहितमनमना अन्तस्याहीराज्ञो रेष्मयत्मशरद्भिः सप्तास्याशन्मृदयः सप्तमिदकृताः देवाद्यक्तं तन्वाराः अबद्धन् पुरुषं वशं तन्यक्तं महिषि प्रोक्षन् पुरुषं दातमकृतः देवायुन्ता साध्याशश्चये तस्मात् यज्ञात् सर्वभूतः सम्पुरं वशराज्यं रोगस्ताकश्चक्रे वाज्ञान आरण्यात् ग्राम्याश्चये तस्मात् यज्ञात् सर्वभूतः यतः सामान्यज्ञे छन्दाहङ्कुरे तस्मात् यस्तस्मात् जायत तस्मादश्वाजायन्त एकेजो भयाततः रामहन्मे तस्मात् जातायावयः यत्पुरुषं विदतः यथापि कल्पयन् पङ्गमस्य को बाहो बाहोरोपादावच्छेदे ब्राह्मणो सुगमासि बाहुराजन्यः कुतः पुरुषेत्येष्यः अद्यागं शूद्रो जायत चन्द्रमामनसो जातः यक्षो सूर्यो जायत आदित्यश्चाग्निश्च प्राणात् वायो जायत नाभ्यासीदन्तरिक्षं शीर्ष्णोद्योस्तमवर्तत अध्यात्ममध्यस्वानुराग तथा लोकाकर्णकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवनन्तमहस्तभारे सर्वाणि रूपाणि धीरः नामानि उत्तरभूतं जनास्ते दाता पुरस्ताद्यमदाधार शक्रपुत्तापदश्रस्तः अयन्ताहते होते नान्यक्पन्थाय नाय विद्यते यज्ञेन यज्ञवेदन्त देवाः ताधर्माणि प्रथमान्यासं देहनागं हेमाश्चरन्ते न पूर्वे साध्यासन्त देवाः अद्य सम्भोध पृथिव्येन साक्षात् विश्वकर्मणः समवर्तदाधि तस्य प्रश्नादिवक्त्रमेति अस्मदस्य विश्वमादानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यमनन्तमसम्परस्तात् वयं विद्वाहमते भवति नान्यकुन्धाविद्येजनाय प्रजापतिशोद्धयन्तः अजायमानः होदावजायते सुवीराः प्रजान्तयानाः
मरीचीनां पदमिच्छन्ति वेदतः यो देवेभ्यः आदपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रचादिब्राह्मणे चं ब्राह्मं जनयन्तः देवाभिरवरन् यस्तेवं ब्राह्मणो विद्यात् अस्य देवा सन्मसे दीक्षते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्रानुरूप अश्वनं व्यात्तो इष्टं मनिषाना अमं मनिषाना कच्चा है इष्टं मनिषाना अमं मनिषाना सर्वं मनिषाना तच्छञ्जोरावणीमहे कादं विघ्नाय कादं विघ्नमते देवी स्वस्तिरस्तनः स्वस्ति बोलो स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिकाभेजनं शन्नास्तद्यपते शञ्चरस्पते ॐ शान्तिः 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 हिरण्यवर्णां हरणीं सुवर्णदस्रजा चन्द्रामणिमये लक्ष्मीं जातवेदोपावः तां मावह जातवेदो लक्ष्मीमर्मगामिनीं यस्यां हिरण्यं विल्येयङ्गावश्यं पुरुषाः अश्वपूर्वामणमध्यास्तिनालप्रबोधने श्रियं देवी बहुपये श्रीरमादेवी दुहितां तां सोऽस्मितां हिरण्यस्वनागारामात्रान्तरं दें तृप्तां तर्पयन्तीं पद्मे स्तुतां मुक्तवर्णां तामिहमप्ये श्रियं चन्द्रां प्रभासां यस्यार्जुनं दें येन लोके देवदुष्टामदारां तामट्यवर्णां तपसा जलन्तीं वैरोजनीं क्रमुले दुष्टां दुर्गां देवीं शनं लक्ष्मीर्मेण सदां ब्राह्मणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोद्गल्भः तस्य भान्तरायाश्च बाह्या लक्ष्मीः एतमां देवतकः कीर्तिश्च मृणादः जातरभोदोऽस्मिनाश्रयस्मिन् कीर्तिमध्यं ददातु मे क्षिप्तिमासावदां ज्येष्ठां लक्ष्मीर्नाशयाम्यः उपदमृतमान्दमे गृहात् अन्धद्वारां द्वारशामच्चिविष्टाङ्गेशनी ईश्वरीं नरभूता तामिहापप्पये श्रियं श्रीर्मे भजत लक्ष्मीर्मे नश्यत अनः वाजः सत्यमशीमहे वसूनां धर्ममन्नस्य मे श्री श्रीरां भजः कर्तमेण प्रजाभूतामय सम्मतगर्तमा श्रियं वासे मे कलय मातरं वर्धमानिनीं आपश्रन्तस्निग्धानिपेसमे गृहे सुदेवीं मातं श्रियं वासे मे कलय आभ्यां यकर्णीं जष्टिं सुवर्णां हिमवानिनीं सूर्यां हिरण्ये लक्ष्मीं जातवेदामामः आभ्यां वस्करणीं वस्कन्दकलावस्मानिनीं चन्द्रां हिरण्ये लक्ष्मीं जातवेदामामः तां माहदातवेदावस्कन्दकलावस्मानिनीं यस्यां हिरण्यं घोरङ्गावरास्योत्वा इन्द्रेयं पुरुषाणः महाविभेषणस्मिन् देहे अन्नो लक्ष्मी प्रचोदयात् यश्रेष्ठेता भूत्वारोगाराजन्मः एकस्मिन् हस्मिन् आनन्दस्कन्दवसेवाविपेदेशुदाः वयस्ते पुत्रा सेन्ते देवता पद्मासने पद्मभूरपद्मास्ते ब्रह्मणे ब्रह्मां वयस्करत्नास्ते भवत्तं धाम्यः अस्मिरायुवदनाये महागले गङ्गे सदां देवी पदपदानां विषये तत्रमोदनं धान्यं मस्तिष्काय विगोधं विद्यानां वचमाता आदिष्मन्दं करोदमा चन्द्राभां लक्ष्मीमीशानां सूर्याभां हृदयेश्वरे इन्द्रसूर्यात्मदेवाः वीरहालक्ष्मीदास्महे धनमग्रधनं वायुधनं सूर्योधनं मधुः धनमिन्द्राभरणं धनमष्टने वैनदेय सोमं सोमं मृदपुत्रः सोमन्दनस्लोमराभजता सोमनि अक्रोधाजमात्सर्जं भवनामपतिः भवन्ति गतमन्यानां भक्तानां एतोक्तं जपेत् सदा ॐ ऋषयोरस्य विद्युतः रोहं सर्वबीजान्यमब्रह्मत्पिशोमोदिः पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मलायताक्षी विश्वप्रिये विष्णुमनोनुकूले तत्पादब्रह्मेणस्वा तासा पद्मादनस्था पद्मत्रायताक्षी गम्भीरा वर्तनाभिः समुदाहृतवस्त्रोत्तरीया लक्ष्मी दिव्यैर्गजेन्द्रैर्मणिकलखचितैः स्थापतैः मकुम्भैः नित्यं सा पद्महस्ता अमोषगृहे सर्वमान्नलयुक्ता लक्ष्मी चिरन्मयां हिरण्यभामेश्वरीं वासे भवसेनतां वेदवीतां पुरां श्रीमन्मङ्गलाख्यां भद्रब्रह्मेन्द्रगङ्गाधरां स्वां प्रियोगितम्भ्रेन्द्रभजां वन्दे मुकुन्दप्रियां भरत्वेरमोक्षलक्ष्मी सरस्वती वीरलक्ष्मीश्चां जगन्नाम सर्वदा रां भैरवभैरवद्रां वैरवन्दे नवरात्रस्थां नानार्जुकोटिप्रतिभां प्रयत्रां देहमम्बां जगदीश्वरीं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणे नमोस्तुते आदर्शेने तन्नो लक्ष्मी प्रचोदयात् नीराजनं दर्शयामि लक्ष्मीगणपतिदेवतां नमो नमः जय बोलो गणेश महाराज की जय महागणपति महाराज की जय महागणपतिदेवताभ्यो नमो नमः ॐ सहस्रशीर्षं देवं
विश्वाक्षं विश्वजम्भव विश्वन्नारायणं देवमक्षरं परमं पद विश्वदं परमान् नित्यं विश्वन्नारायणं हरं विश्वमेवेदं प्रशस्तदेवदे हरिं विश्वस्यात् समद्रवते सावित्र्यानो देवी भज्जङ्गे महोधरणे महास्यस्तदा शृङ्गे शृङ्गे यज्ञे यज्ञे भेषणे इन्द्रपत्नी व्यापने सरसिजः वायुपदे दरसयने स्वयन्धाराय अत्यन्तापरिवेदने सौपरिदत्तङ्गाय कृष्णमत्ने नमहें देवीं माधवीं माधवप्रिया लक्ष्मीं प्रेसखीं देवीं रां व्यक्तितमल्लः अनुद्धराये विद्महे सर्वसिद्धे च धीमहि तन्नो धरा प्रचोदयात् शन्वन्यश्रवणापदस्य गोप पुण्यावसरणमाचो ह्रीं देवीं विष्णुपत्नीं मजूर्या नदीचे मेनां हविषाजामः वेदा विष्णुगाजावचक्रमे ह्रीं दिवं पृथिवीमन्तरिक्षम् अश्वयच्छमान पुण्यकृष्णजमानागमदे अदितर्देवागं धर्मा मनुष्याः यदरोधरास्ते अदितर्देवागं धर्मा मनुष्याः यदरोधरास्तेषागं सर्वभूतानां माता मेदिनी महता महेशा सावित्री गायत्री जगत्पृथिवी पृथ्वी बहुला विश्वा भूता गतमाकायास सत्येत्यमते देवतिष्ठः ओम शक्तिर्दावनं दोतिथे राम सावाकदा अत्वादखा सत्यानजाने भद्रेषा लक्ष्मीर्निहितादिवाचे ओम शान्ति शान्ति शान्तिः ओम लीलां देवीगं शरणमहं प्रपद्ये शतरशतरसे नमः गृणाहि घृतवती सवितरादिपत्नी पयस्वतीरन्तिरासान अस्तु ध्रुवादिशां विष्णुपत्न्यघोरास्येषान सहसोया मनोदा बृहस्पतिर्मातरिश्वादवायः सन्धवानावाद अभिनागृणन्द विष्टम्बादिवा धरुणः पृथिव्या अस्येषाना जगतो विष्णुपत्नी विष्णुपत्नी च विद्महे श्रीभोजख्ये च धीमहि तन्नो नीला प्रचोदयात् ओम शान्ति शान्ति शान्तिः जातवेदसे सुनमाम सोममरादे यतो निदहाति वेदः सर्वदुर्गाणि विश्वा नावेदसन्दं दुरिदाब्धिग्निः तामग्निवर्णां तपसाचरन्ति वैरोजनीं कर्मुणे चतुष्टाः दुर्गां देवीं शनहते नमः अग्नेत्तं पारयानं च अस्मान् सत्यपदुर्गाणि विश्वा ओश्चपत्ते पुहराणवरणे भवातोगाय नयाशं जाः विश्वारणो दुर्गः यादवेदस्कन्धन्वनावादृतादर्शे अग्नेत्रं मनसा गुणाः नागं बोध्यमदातनोः पतनादितको सहमानवक्रमग्निको परमाशिरस्तात् तलप्रदुर्गाणि विश्वाक्षामध्येव अतिदुर्गात्यग्निः प्रत्नोषकमेभ्य अध्वरे सनाच्चहोदारं शिरसि स्वाञ्चाकेतरवं कृपयस्व सुब्धिर्भगवायस्व रोगजनधन्वेन्द्रष्टावसन्तरेण नागस्य पष्टमो संवधार वैष्णवेन लोकजमादेन्द कात्यायनाय विद्महे कन्युकुमार धीमहि तन्नो दुर्गे प्रचोदयात् ॐ शान्ति शान्ति शान्तिः ॐ यस्ते मन्यो वेदत्वचितः बोधपश्यति विश्वाभाषको साह्यामता समार्यन्वयायुज सहस्रेतः दातः मञ्जुरिन्द्रो मञ्जुरेव तादेव मञ्जुरः दावरुणो जातवेदाः अन्यं शायेन देवानो शीर्य माहिनो मञ्जोदपादोषाः धीः मञ्जोदभस्त्रीय तपासायजामजहरित्रो न अमित्रः वृत्रः तस्यादिश्च सोऽन्यभारात्पन्नाः ब्रह्मण्यो अभिभूत्योज अयं भोत्थामो अभिमादिशाः यस्पजरसरस्सः वानस्मात् भोत्पदानाशुभिः भागस्तन्नमपरेद अस्मिन् वक्तत्वा देहस्य प्रेमः अन्वामन्यो गतुर्गीराहं स्म तदोर्पददेयायनैः अजं दे अस्य भवेः चर्वान् राजेजेरस्ताहुरे विषधायः अन्यो वच्यन् अभिमानावस्वः अदस्य अतभोध्यामेः दक्षिणेः दक्षिणतः वामेधा वृत्राणलिङ्गनाभूरि युहोमे देहरणं मध्व अग्रभूपां क्षिप्रातमापि भाव अयामन्य शरधामारजं च हरिषामानाशरधामारत्वः दिग्मेशमायुध सन्दिदान विप्रियो तनरो अग्निरूपाः अग्निरुण्यभिरस्साधनेन हेरणस्य हरे होदयेधि अस्माभित्रान् भास्वेदो धर्मान शास्त्रमन्यो अभिमानवस्मे यजन्मनन्द्रामनन्महेस्त्रो अत्रं देवानो नन्वारो रुद्रेवधेवन्यत्नो एको भवो नामाशमञ्जेरिदाहं रञ्जेरञ्जेवाधे सपत्तरत्मया यजावेन्द्यमन्तं घोषं दियाय विन्महे येषयिन्द्रैवानप्रभो अस्माकं मन्योरिवामावेह यन्देनामाधरे गणेशन्मानं सुनगुणः आहूत्याधारक्तारं तत्त्वा रामन्योदहमेध्ये नमः नरस्यापरोहं
शांता प्रदेशमंतरिक्षं योर्नो निर्भयं नास्त शांति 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 ओम तन्नो नारपवरां मादेश्वानन्दस्तवसूर्यः आहानि सम्भवन्तनस्य गम्रात्रः प्रदशीतः समधानो वृक्षसमादित्यमुदेतनः शिवानश्चन्दमाहोदमेधा सरस्वती माते व्योमसन्तुषे यदा देवास्पशिवास्तमत्वा समन्तो भूयास्मावास्तो चित्मत्यवास्तस्य भूया योऽस्मान् वेष्टयञ्च वयं विस्मः किरण आवातवाहि भेषज ॐ प्रतिष्ठाय प्रतिष्ठावन्तो भूयास्मा प्रतिष्ठाय चित्मत्यप्रतिष्ठस्य भूया योऽस्मान् वेष्टयञ्च वयं विस्मः आवातवाहि भेषजं निपातवाह यत्रः तवः विष्टभेषजो देवाः योगयीयते कामो वारो वारान्धारावरावरः क्षम्ये अन्यनावारपराञ्जामावयत्रः यतोमापिने मतस्य नैव्यः अतानादेः देवसेनतानादेः देवः अतानामहावहवादावादभेदः शम्भोर्मजाभोर्णादे वरामं शिवासुर इन्द्रस्य गृहोजमुन्द्रा प्रपद्ये सगस्ताश्वः आयन्मे अस्ततेरा भूः प्रपद्ये भव प्रपद्ये शिव प्रपद्ये भूर्भवस्य व प्रपद्ये वायं प्रपद्ये तां देवतां प्रपद्येष्मानवाहनं प्रपद्ये प्रजापतेर् ब्रह्मकोशं ब्रह्म प्रपद्ये ॐ प्रपद्ये अन्तरिक्षं उर्वन्तरं बृहदग्नयः पर्वताश्च यावानस्वस्त्यास्वस्त्यवान्तया तस्यास्वस्त्यवानसानि प्राणापानो मृत्योर्मापादं प्राणापानो आमाहारिष्टं मयि मेधां मयि प्रजा मयि यज्ञस्तेनो दधान मयि मेधां मयि प्रजा मयि इन्द्रियं दधान मयि मेधां मयि प्रजा मयि सूर्य ध्यायो दधातो यथिरक्ते परिपादमस्मा नरिष्टे परश्विना सौभगेभिः तन्नो मित्रवर्णो मामहन्त मतिसिंहः पृथिवीवदज्योः अयानश्चित्र आभवदोषदावदस्सः अया दृष्टया वदा तस्माहत्योवदान भगम्भिच्चामः स्वतन्त्रः षडादिदारदेवस अवेजवस्सखेनामविदाजन द्रोणां शतं भवास्योतिभिः अयस्व पर्णापसेदरन्त्रं प्रियमेधः दशयोराधमानाः अबद्धान्तमोर्महि शन्नो देवीर्विष्टाय आवाहवन्तु वेदये शन्योर्विश्ववन्तनः ईशानावार्याण इन्द्रेश्चरधनेनाम् अपोयाचामि भेषज सुमित्राण आपोषते मित्रास्तस्मै भूया तुर्योऽस्मान् वेष्टयञ्च वयं विष्मः आपोष्टमवस्थानवोच्चेधादन हेरणाक्षरे यो वश्यवदमोरसस्तस्य भायदेहनः शरीरमादरः यस्मारङ्गमवः यस्य क्षयः आपो जनेधादिनः ॐ पृथिवी शान्ता नीलण्डि पृथिवी शान्ता साग्निना शान्ता सा मे शान्ता अष्टकं शमयतो अन्तरिक्षकम् अंतरिक्षकं शान्तं तद्वायुना शान्तं तन्मे शान्तकं शमयतो यो शान्ता साधित्येन शान्ता सा मे शान्ताष्टकं शमयतो पृथिवी शान्तिरन्तरिक्षमो शान्ति यो शान्तिर्शान्तिरवान्तरदिशा शान्तिरग्निशान्तिर्वायुशान्तिरादित्यः शान्ति चन्द्रमाशान्तिर्नक्षत्राणि शान्ति आपशान्तिरोषधयशान्तिर्वनस्पतयशान्तिर्गौः शान्ति अजाशान्तिरश्वशान्ति पुरुषशान्तिर्ब्रह्मशान्तिर्ब्राह्मणशान्ति शान्तिरेव शान्तिः शान्तिर्मे अस्तु शान्तिः अयाहगं शान्त्या सर्वशान्त्या अत्यन्तिपदेजुस्पदे च शान्तिं करोमि शान्तिर्मे अस्तु शान्तिः श्रीश्चतुश्चतपा मेधा प्रतिष्ठा श्रद्धानित्यं धर्मश्चेतानि मोत्तिष्ठन्तमनोत्तिष्ठन्तमागश्रीश्च श्रीश्चतुश्चतपा मेधा प्रतिष्ठा श्रद्धानित्यं धर्मश्चेतानि भावाहारदः उदादिशा स्वादिशो दोषिनी नागं हेन सत्यस्मैरस्तावदागमना हेनाक्षि तच्चक्षुर्देहमनस्ता चक्रमचरदा अस्येम शरदश्शतं जीवेम शरदश्शतं नन्दाम शरदश्शतं मोदाम शरदश्शतं भवाम शरदश्शतं शृणवाम शरदश्शतं प्रप्रभाम शरदश्शतीदास्याम शरदश्शतं ज्योत्यसूर्यं दृशे यवदगान् महतोर्णवाः बिभ्राजमानः शरीरस्य मध्या समावशभारोहिताक्षः सूर्याविपश्चिन्मनसापनाद ब्रह्मणश्चोदन्यस्य ब्रह्मण आनेस्थ
ब्रह्मणा महेधारतिमेनेन महदन्तरिक्षं दिवन्ताधारपतिवेगं सदैव यदहं वेदसन्धारयामि मावत्वेदो दिवस्तसुतो मेधामनीषे मावशदागं समेते भौतस्य भव्यस्यावरुद्धि सर्वमायुरयानि आभिर्गेभिर् वनमाप्य हरिवापत्यमानः यदा स्तोतृभ्यो महिगोत्तरभूयिष्ठभाय अथदे स्याम ब्रह्मत्रावादिष्पदन्न माहासीत् ॐ शान्तिः श्रीलक्ष्मीगणपतिदेवताभ्यो नमः अमृताभिषेको अस्तु हिरण्याभिषेको अस्तु पुष्पाभिषेको अस्तु सर्वारिष्टशान्तिरस्तु महागणाधिपतिदेवताभ्यो नमो नमः नमस्कारान् समर्पयामि ओम सद्यो जातं प्रपद्यामि सद्यो जाताय मे नमो नमः भवे भवे नाभिभवे भवस्तमा भवोद्धवाय नमः वामदेवाय नमः ज्येष्ठाय नमः श्रेष्ठाय नमः रुद्राय नमः कालाय नमः कलविगणाय नमः कलविगणाय नमः पराय नमः परमपराय नमः सर्वभूतनाय नमः परात्मनाय नमः घोरेभ्यो घोरेभ्यो घोरघोरतेभ्यः शन्नो मित्रश्चं वरुणः शन्नो भवत्तर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुर्क्रमः ब्रह्मणे नमस्ते वाय ॐ त्वमेव प्रत्यक्षं ब्रह्मादे त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि पदं वदिष्यामि नित्यं वदिष्यामि तन्मां वदो भक्तारं वदो औदभक्तारं
నిరంతర సమస్త కళాకలాపం సంపత్కరం బౌరం గిరిజాకుమారం లంబోదరం గజముఖం ప్రణవస్వరూపం లక్ష్మీ గణేశమఖిలాశ్రిత కల్పభూజం. ఈరోజు శ్రీ లక్ష్మీ గణపతి దేవాలయంలో సంకష్టహార చతుర్థి సందర్భంగా విశేషంగా అభిషేకాలు, పూజలు, అర్చనలు, అలంకరణలు జరపడం జరిగింది. ఈ దేవాలయం విశిష్ట ఏంటంటే ఎవరు ఏమి మొక్కుకున్నా కూడా వాళ్లకు తగిన కోరికలు తీర్చే లక్ష్మీ గణపతి దేవుడు. ఆయన అందరికి కూడా కోరికలు తీర్చే దేవుడు. ప్రతి ఒక్క భక్తునికి కోరికలు తీర్చే దేవుడు. ఓం శ్రీ గణేశాయ నమః. ఓం శ్రీ లక్ష్మీ గణపతయే నమః. శ్రీ మహాగణాధిపతయే నమః. వక్రతుండ మహాకాయ సూర్యకోటి సమప్రభ నిర్విఘ్నం కురుమే దేవ సర్వకార్యేషు సర్వదా. అనంతకోటి భక్త మహాశీలకి శ్రీ లక్ష్మీ గణపతి దేవాలయం, శ్రీ గణేష్ నగర్ కాలనీ, అమీర్పేట ఆఫీసర్స్ కాలనీ, పంజాగుట్ట కిందకు వస్తుంది. పంజాగుట్ట అమీర్పేట మధ్యలో మనకు ఈ దేవాలయము 25 సంవత్సరాల క్రితం స్థాపించబడినది. ఈ లక్ష్మీ గణపతి దేవాలయాన్ని మాఘ శుద్ధ పౌర్ణమి నాడు ఈ యొక్క విగ్రహ ప్రతిష్ఠా కార్యక్రమం అనేది నిర్వహించడం జరపబడిందన్నమాట. ఆ రోజు నుంచి ఈ రోజు వరకు కూడాను నిర్విరామంగా స్వామివారి యొక్క దేవాలయంలో ప్రతి మాసము కూడా విడవకుండా కూడా సంకష్టహర చతుర్థి అంటే చాలామంది ఇళ్లలో స్త్రీలు కానీ పురుషులు కానీ అలాగే వివాహం కాని వారు కానీ ఉద్యోగం రాని వారు కానీ అలాగే మానసిక స్థితిగతులు సరిగ్గా లేని వారు కానీ వీరందరూ కూడా ఈ యొక్క సంకష్టహర చతుర్థిని ఎక్కువగా చేస్తూ ఉంటారన్నమాట. దాని యొక్క అర్థం ఏమిట్రానంటే ప్రాతకాలం నందే కూడా ఉపవాసంగా ఉండి పాలు పండు మాత్రమే తీసుకుని ఆహార పదార్థాలన్నీ కూడా త్యజించి చక్కగా రాత్రి చంద్రదర్శనం అంటే చంద్రోదయం అని ఉంటుందన్నమాట. ఏనాడైతే సంకష్ట చతుర్థి వ్రత దీక్షను మనం చేస్తామో ఆ యొక్క సంకష్ట చతుర్థి వ్రత దీక్షని రాత్రి చంద్రదర్శనం చేస్తేనే వాళ్ళకి ఆ యొక్క రోజంతా కూడా ఉన్నటువంటి ఉపవాస ఫలితం అనేది లభిస్తుంటుంది అన్నమాట. మన దేవాలయంలో మనం ప్రతినిత్యము ప్రతి ఒక్క మాసమును కూడా సాయంకాలం మొదటగా గణపతి లక్ష్మీ గణపతి హోమాన్ని అలాగే స్వామివారికి విశేష ద్రవ్యాలతో అభిషేకము అలాగే విశేషముగా అలంకరణ పంచహారతి అలాగే తీర్థప్రసాద వినియోగం మంత్రపుష్పము ఇత్యాది కార్యక్రమాలన్నీ కూడా మనము దేవాలయంలో నిర్వహించగంతపడుతూ ఉన్నాయి. ఈ యొక్క కార్యక్రమం అంతా కూడా సర్వే జనాః సుఖినో భవంతు సమస్త సన్మంగళాని భవంతు.